ये तु सर्वाणि कर्माणि ये तु सर्वाणि कर्माणि ये तु सर्वाणि कर्माणि ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः मयि सन्न्यस्य मत्पराः मयि सन्न्यस्य मत्पराः मयि सन्न्यस्य मत्पराः ये तु सर्वाणि कर्माणि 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 मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन अनन्येनैव योगेन अनन्येनैव योगेन अनन्येनैव योगेन मां ध्यायन्त उपासते मां ध्यायन्त उपासते मां ध्यायन्त उपासते मां ध्यायन्त उपासते अनन्येनैव योगेन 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 मां ध्यायन्त उपासते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते।